समुन्मीलत्संवित्कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदालापातष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषात् गुणमखिलमभ्यः पयैव समुन्मीलत्संवित्कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदालापातष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषात् गुणमखिलमभ्यः पयैव समुन्मीलत्संवित्कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदालापातष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषात् गुणमखिलमभ्यः पयैव समुन्मीलत्संवित्कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदालापातष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषात् गुणमखिलमभ्यः पयैव समुन्मीलत्संवित्कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदालापातष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषात् गुणमखिलमभ्यः पयैव समुन्मीलत्संवित्कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदालापातष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषात् गुणमखिलमभ्यः पयैव समुन्मीलत्संवित्कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदालापातष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषात् गुणमखिलमभ्यः पयैव समुन्मीलत्संवित्कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदालापातष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषात् गुणमखिलमभ्यः पयैव समुन्मीलत्संवित्कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदालापातष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषात् गुणमखिलमभ्यः पयैव
समुन्मीलत्संवित्कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदालापातष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषात् गुणमखिलमभ्यः पय इव समुन्मीलत्संवित्कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदालापातष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषात् गुणमखिलमभ्यः पय इव समुन्मीलत्संवित्कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदालापातष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषात् गुणमखिलमभ्यः पय इव समुन्मीलत्संवित्कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदालापातष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषात् गुणमखिलमभ्यः पय इव समुन्मीलत्संवित्कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदालापातष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषात् गुणमखिलमभ्यः पय इव समुन्मीलत्संवित्कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदालापातष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषात् गुणमखिलमभ्यः पय इव समुन्मीलत्संवित्कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदालापातष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषात् गुणमखिलमभ्यः पय इव समुन्मीलत्संवित्कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदालापातष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषात् गुणमखिलमभ्यः पय इव समुन्मीलत्संवित्कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदालापातष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषात् गुणमखिलमभ्यः पय इव